ललिता सहस्रनामस्तोत्रम्। ध्यानम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरामृतां मयूखैः अहमित्येव विभावये भवानी। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्ड सम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्य च कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रबिभ्राजदडिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्रलक्ष्मी परिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारि नासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा निजसल्लापमाधुर्य विनिर्भर्तृतकच्छपी मन्दस्मितप्रभापूरमज्जत्कामे समानसा अनाकलित सादृश्य चुबुकश्रीविराजिता कामेशबद्ध माङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गद केयूर कमनीय भुजान्विता रत्नग्रैवेय चिन्ता कलोल मुक्ता फलान्विता कामेश्वर प्रेम रत्नमणि प्रतिपणस्तनी नाभ्यालवाल रोमाणि लता फलकुचद्वयी लक्ष्य रोमलता समुन्नेय मध्यमा स्तनभारदळन्मध्य पट्टबन्धवळित्रया अरुणारुण कौसुम्भ वस्त्र भास्वत्कटीतटी रत्नकिङ्किणिकारम्य रसनादानुभूषिता कामेश ज्ञात सौभाग्य मार्दवोरुदयान्विता माणिक्य मकुटाकार जानुद्वय विराजिता इन्द्रगोप परिक्षिप्त स्मरतूणाभजङ्घिका गूढगुल्पा कूर्म पृष्ठ जयुष्णु प्रपदान्विता नखदीदिति सञ्चन्न समज्जनतमो गुणा पदद्वय प्रभाजाल पराकृत सरोरुहा सिञ्जानमणि मञ्जीर मण्डित श्रीपदाम्बुजा मराळी मन्दगमना महालावण्य सेवधिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वरान्तस्था शिवा स्वाधीनवल्लभा सुमेरु मध्य शृङ्गस्था श्रीमन्नगरनायिका चिन्तामणि गृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागर मध्यस्था कामाक्षी कामदायिनी देवर्षिगण संघात स्तूयमानात्मवैभव भण्डासुरवधोद्युक्त शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धुरव्रज सेविता अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुध परिष्कृता गेयचक्ररथारूढ मन्त्रिणी परिसेविता किरिचक्ररथारूढ दण्डनाथ पुरस्कृता ज्वालामालिनिका क्षिप्त वह्नि प्राकार मध्यगा। भण्डसैन्यवधोद्युक्त शक्ति विक्रमहर्षिता। नित्या पराक्रमाटोपनिरीक्षण समुत्सुका। भण्डपुत्रवधोद्युक्त बाला विक्रमनन्दिता। मन्त्रिण्यम्बा विरचित विषङ्गवधतोषिता। विशुक्र प्राणहरण वाराही वीर्यनन्दिता। कामेश्वर मुखालोक कल्पित श्री गणेश्वर। महागणेश निर्भिन्न विघ्न यन्त्र प्रहर्षिता। भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी। कराङ्गुलि नखोत्पन्न नारायण दशाकृतिः। महापाशुपतास्त्राग्नि निर्दग्धासुर सैनिका। कामेश्वरास्त्र निर्दग्ध सभण्डासुर शून्यका। ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभव। हर नेत्राग्नि सन्दग्ध काम सञ्जीवनौषधिः। श्रीमद्वाग्भव कूटैक स्वरूप मुख पङ्कज। कण्ठाधःकटि पर्यन्त मध्यकूट स्वरूपिणि। शक्तिकूटैक तापन्य कट्यधो भागधारिणि। मूलमन्त्रात्मिका मूलकूटत्रय कणेबरा। कुलामृतैक रसिका कुल सङ्केत पालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचार तत्परा। मूलाधारैक निलया ब्रह्म ग्रन्थि विभेदिनी। मणिपूरान्तरुदिता विष्णु ग्रन्थि विभेदिनी। आज्ञा चक्रान्तराळस्था रुद्र ग्रन्थि विभेदिनी। सहस्राराम्बुजारूढा सुधा साराभिवर्षिणी। तटिलता समरुचि षट्चक्रोपरि संस्थिता। महाशक्तिः कुण्डलिनी विसतन्तुतनीयसी। भवानी भावना गम्या भवारण्य कुठारिका। भद्रप्रिया भद्रमूर्तिर्भक्त सौभाग्यदायिनी। भक्तप्रिया भक्तिगम्या भक्तिवस्या भयापहा। शाम्भवी शारदाराध्या सर्वाणि शर्मदायिनी। शाङ्करी श्रीकरी साध्वी शरश्चन्द्र निभानना। शातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा। नीरागारागमधनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्ममा ममता हन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोध शमनी निर्लोभा लोभनाशिनी। निस्संशया संशयज्ञी निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्न्यासा मृत्युमधनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचार शमनी दोषवर्जिता। सर्वज्ञा सान्द्र करुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणि। महेश्वरी महादेवी महालक्ष्मी मृडप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महैश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरव पूजिता। महेश्वर महाकल्प महाताण्डव साक्षिणी। महाकामेश महिषी महात्रिपुर सुन्दरी। चतुष्टष्ट्युपचाराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटि योगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डल मध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना। पार्वती पद्मनयना पद्मराग समप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञान घनरूपिणी। ध्यान ध्यातृध्येय रूपा धर्मा धर्म विवर्जिता। विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदा शिवानुग्रहदा पञ्चकृत्य परायणा। भानुमण्डल मध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभ सहोदरी। उन्मेष निमिषोत्पन्न विपन्न भुवनावलिः। सहस्रशीर्ष वदना सहस्राक्षी सहस्रपात्। आब्रह्मकीट जननी वर्णाश्रम विधायिनी। निजज्ञारूप निगमा पुण्या पुण्यफलप्रदा। श्रुतिसीमन्त सिन्दूरी कृत पादाब्जधूलिका। सकलागम सन्दोह सुक्ति सम्पुट मौक्तिका। पुरुषार्थ प्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिका नादि निधना हरिब्रह्मेन्द्र सेविता। नारायणी नादरूपा नाम रूप विवर्जिता। ह्रीङ्कारी ह्रीमती हृज्या हेयोपादेय वर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रणत्किङ्किणि मेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। राशाकरी राक्षसघ्नी रामा रमणलम्पटा। काम्या कामकलारूपा कदम्ब कुसुमप्रिया। कल्याणी जगती कन्दा करुणारससागरा। कलावती कलालासा कान्ता कादम्बरी प्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी। विधात्री वेद जननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रसि क्षेत्र क्षेत्रज्ञपालिनी। क्षयवृद्धि विनुर्मुक्ता क्षेत्रपाल समर्चिता। विजया विमला वन्द्या वन्दारुजनवत्सला। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाश विमोचिनी। संहृता शेष पाषाण्डा सदाचार प्रवर्तिका। तापत्रयाग्नि सन्तप्त समाह्लादवचन्द्रिका। तरुणी तापसाराढ्या तनुमध्या तमोपहा। चितिस्तत्पद लक्ष्यार्था चिदेकरसरूपिणी। स्वात्मानन्दल विभूत ब्रह्माद्यानन्द सन्ततिः। परा प्रत्यच्यति रूपा पश्यन्ती परदेवता। मध्यमा वैखरी रूपा भक्तमानस हंसिका। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता। शृङ्गार रस सम्पूर्णा जया जालन्धर स्थिता। ओढ्यानपीठ निलया बिन्दुमण्डलवासिनी। रहो यागक्रमाराध्या रहस्तर्पणतर्पिता। सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता। षडङ्ग देवता युक्ता षाड्गुण्य परिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाण सुखदायिनी। नित्या षोडशिका रूपा श्रीकण्ठार्थ शरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूल प्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। महाकामेश नयन कुमुदाह्लाद कौमुदी। भक्तहार्दतमोभेद भानुमध्वानु सन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा। चिच्चक्तिश्चेतना रूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजवृन्द निषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सीम महिमा नित्य यौवना मदशालिनी। मदघूर्णित रक्ताक्षी मदपाटलगण्डभूः। चन्दनद्रोदिग्धाङ्गी चाम्पेय कुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी। कुलकुण्डालया कौलमार्ग तत्पर सेविता। कुमारगणनाधाम्बा तुष्टिः पुष्टिर्मतिधृतिः। शान्ति स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी शुभ्रु शोभना सुरनायिका। कालकण्ठी कान्तिमती क्षोभिनी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्ध चक्र निलया रक्तवर्णा त्रिलोचना। खट्वाङ्गादि प्रहरणा वदनैक समन्विता। पायसान्न प्रिया त्वक्स्था पशुलोक भयङ्करी। अमृतादि महाशक्ति संवृता डाकिनीश्वरी। अनाहताब्ज निलया श्यामा भावदनद्वया। ध्वंसोज्ज्वलादि मालादि धरा रुधिर संस्थिता। कालरात्यादि शक्त्योघवृता स्निग्धौदन प्रिया। महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी। मणिपूराब्ज निलया वदनत्रय संयुता। वज्रादिकायुधोपेता डामर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गुढा न प्रीतमानसा। समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाध्यायुध सम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दध्यन्नासक्त हृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी सहस्रदल पद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलाभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या वियदादि जगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायिनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासना लभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसा मत्ता मातृका वर्णरूपिणी महाकैलासनिलया मृणाल मृदुदोर्लता महनीया दया मूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करी भूतकमला कोटिसेविता शिरस्थिता चन्द्रनिभा फालस्तेन्द्रधनुप्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधि गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटि ब्रह्माण्ड जननी दिव्यविग्रह क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्रयक्षरी दिव्यगन्धाढ्या सिन्धूरतिलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रह सर्ववेदान्त संवेद्या सत्यानन्द स्वरूपिणी लोपामुद्रार्चिता लीला क्लप्त ब्रह्माण्ड मण्डला अदृश्यादृश्य रहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छा शक्ति ज्ञान शक्ति क्रिया शक्ति स्वरूपिणी सर्वधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मैक्यैकस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्द बलिप्रिया भाषारूपा बृहस्सेना भावा भावविवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजकृपा राजपीठ निवेशित निजाश्रिता राज्यलक्ष्मी कोशनाथा चतुरङ्ग बलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला दीक्षिता दैत्य शमनी सर्वलोकवशङ्करी सर्वार्धदात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधि विनिर्मुक्ता सदा शिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गुणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्र्या सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादि समाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी। नाम पारायण प्रीता नन्दी विद्या नटेश्वरी विद्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी दास्य प्रियालयकरी लज्जारम्भादिवन्दिता भवदा वसुधा वृष्टिः पापारण्यदवानला दौर्भाग्यतूलवातूला जराध्वान्तर विप्रभा भाग्याब्धिचन्द्रिका भक्त चित्तकेकि घना घना रोगपर्वत दम्भोळि मृत्युदारुकुठारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गधात्री सुभगा त्रयम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुरादर्शा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। ॐ श्री ललिता सहस्रनाम स्तोत्रम् ध्यानम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरामृतां मयूखैः अहमित्येव विभावये भवानी। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम्। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्ड सम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्य च कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदडिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका वक्रलक्ष्मी परिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारि नासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोद समाकर्षद्दिगन्तरा निजसल्लापमाधुर्य विनिर्भक्तिकच्छपी मन्दस्मितप्रभापूरमज्जत्कामे समानसा अनाकलित सादृश्य चुबुकश्रीविराजिता कामेशबद्धमाङ्गल्य सूत्रशोभितकन्धरा कनकाङ्गद केयूर कमनीय भुजान्विता रत्नग्रैवेय चिन्ताकलोल मुक्ता फलान्विता कामेश्वर प्रेम रत्नमणि प्रतिपणस्तनी नाभ्यालवाल रोमाणि लता फलकुचद्वयी लक्ष्य रोमलता धारता समुन्नेय मध्यमा स्तनभारदळन्मध्य पट्टबन्धवळित्रया अरुणारुण कौसुम्भ वस्त्र भास्वत्कटीतटी रत्नकिङ्किणिकारम्य रसनादानुभूषिता। कामे सज्ञात सौभाग्यमार्दवोरुदयान्विता। माणिक्य मकुटाकार जानुद्वय विराजिता। इन्द्रगोप परिक्षिप्त स्मरतूणा भजङ्घिका। गूढगुल्पा कूर्म पृष्ठ जयिष्णु प्रपदान्विता। नखदीधिति सञ्चन्न समज्जन तमो गुणा। पदद्वय प्रभाजाल पराकृत सरोरुहा। सिञ्जानमणि मञ्जीर मण्डित श्रीपदाम्बुजा। मराळी मन्दगमना महालावण्य सेवधिः। सर्वारुणा नवद्याङ्गी सर्वाभरणभूषिता। शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा। सुमेरु मध्य शृङ्गस्था श्रीमन्नगर नायिका। चिन्तामणि गृहान्तस्था पञ्चब्रह्मासना स्थिता। महापद्माटवी संस्था कदम्बवनवासिनी। सुधा सागर मध्यस्था कामाक्षी कामदायिनी। देवर्षिगण संघात स्तूयमानात्मवैभवा। भण्डासुरवधोद्युक्त शक्ति सेना समन्विता। सम्पत्करी समारूढ सिन्धुर व्रज सेविता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। चक्रराजरथारूढ सर्वायुध परिष्कृता। गेय चक्ररथारूढ मन्त्रिणी परिसेविता। किरिचक्ररथारूढ दण्डनाथ पुरस्कृता। ज्वालामालिनिका क्षिप्त वह्नि प्राकार मध्यगा। भण्ड सैन्यवधोद्युक्त शक्ति विक्रम हर्षिता। नित्या पराक्रमाटोप निरीक्षण समुत्सुका। भण्डपुत्र वधोद्युक्त बाला विक्रम नन्दिता। मन्त्रिण्यम्बा विरचित विषङ्ग वधतोषिता। विसुक्र प्राणहरण वाराही वीर्यनन्दिता। कामेश्वर मुखालोक कल्पित श्री गणेश्वर। महागणेश निर्विन्न विघ्न यन्त्र प्रहर्षिता। भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी। कराङ्गुलि नखोत्पन्न नारायण रसाकृतिः। महापाशुपतास्त्राग्नि निर्दग्धासुर सैनिका। कामेश्वरास्त्र निर्दग्ध सभण्डासुर शून्यका। ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा। हर नेत्राग्नि सन्दग्ध काम सञ्जीवनौषधिः। श्रीमद्वाग्भव कूटैक स्वरूप मुख पङ्कजा। कण्ठाधः पर्यन्त मध्यकूट स्वरूपिणी। शक्तिकूटैकतापन्य कट्यधो भागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रय कणेबरा। कुलामृतैक रसिका कुल सङ्केत पालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचार तत्परा। मूलाधारैक निलया ब्रह्म ग्रन्थि विभेदिनी। मणिपूरान्तरुदिता विष्णु ग्रन्थि विभेदिनी। आज्ञा चक्रान्तराळस्था रुद्र ग्रन्थि विभेदिनी। सहस्राराम्बुजारूढा सुधा साराभिवर्षिणी। तटिलता समरुचि षट्चक्रोपरि संस्थिता। महाशक्तिः कुण्डलिनी विसतन्तुतनीयसी। भवानी भावनागम्या भवारण्यकुठारिका। भद्रप्रिया भद्रमूर्तिर्भक्त सौभाग्यदायिनी। भक्तप्रिया भक्तिगम्या भक्तिवस्या भयापहा। शाम्भवी शारदाराध्या सर्वाणि सर्मदायिनी। शाङ्करी श्रीकरी साध्वी शरश्चन्द्रनिभानना। शातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा। नीरागारागमधनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्ममा ममता हन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। निःसंशया संशयज्ञी निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्न्यासा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचार शमनी दोषवर्जिता। सर्वज्ञा सान्द्र करुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणि। महेश्वरी महादेवी महालक्ष्मी मृडप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महैश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्य महाभैरव पूजिता। महेश्वर महाकल्प महाताण्डव साक्षिणी। महाकामेश महिषी महात्रिपुर सुन्दरी। चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटि योगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डल मध्यगा। चारुरूपा चारुहासा चारु चन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना। पार्वती पद्मनयना पद्मराग समप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञान घनरूपिणी। ध्यान ध्यातृध्येय रूपा धर्मा धर्म विवर्जिता। विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदा शिवानुग्रहदा पञ्चकृत्य परायणा। भानुमण्डल मध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभ सहोदरी। उन्मेष निमिषोत्पन्न विपन्न भुवनावलिः। सहस्रशीर्ष वदना सहस्राक्षी सहस्रपात्। आब्रह्मकीट जननी वर्णाश्रम विधायिनी। निजज्ञारूप निगमा पुण्या पुण्यफलप्रदा। श्रुति सीमन्त सिन्दूरी कृत पादाब्जधूलिका। सकलागम सन्दोह सुक्ति सम्पुट मौक्तिका। पुरुषार्थ प्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिका नादि निधना हरिब्रह्मेन्द्र सेविता। नारायणी नादरूपा नाम रूप विवर्जिता। ह्रीङ्कारी ह्रीमती हृज्या हेयोपादेय वर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रणत्किङ्किणि मेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। राशाकरी राक्षसघ्नी रामा रमणलम्पटा। काम्या कामकलारूपा कदम्ब कुसुमप्रिया। कल्याणी जगती कन्दा करुणारससागरा। कलावती कलालासा कान्ता कादम्बरी प्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचल निवासिनी। विधात्री वेद जननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रसि क्षेत्र क्षेत्रज्ञपालिनी। क्षयवृद्धि विनुर्मुक्ता क्षेत्रपाल समर्चिता। विजया विमला वन्द्या वन्दारुजनवत्सला। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाश विमोचिनी। संहृता शेषपाषाण्डा सदाचार प्रवर्तिका। तापत्रयाग्नि सन्तप्त समाह्लादव चन्द्रिका। तरुणी तापसाराढ्या तनुमध्या तमोपहा। चितिस्तत्पदलक्षार्था चिदेकरसरूपिणी। स्वात्मानन्दल विभूत ब्रह्माद्यानन्द सन्ततिः। परा प्रत्यच्यति रूपा पश्यन्ती परदेवता। मध्यमा वैखरी रूपा भक्तमानसहंसिका। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता। शृङ्गाररस सम्पूर्णा जया जालन्धर स्थिता। ओढ्यानपीठ निलया बिन्दुमण्डलवासिनी। रहो यागक्रमाराध्या रहस्तर्पणतर्पिता। सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता। षडङ्गदेवता युक्ता षाड्गुण्य परिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाण सुखदायिनी। नित्या षोडशिका रूपा श्रीकण्ठार्थ शरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूल प्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। महाकामेश नयन कुमुदाह्लाद कौमुदी। भक्तहार्दतमोभेद भानुमध्वानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा। चिच्चक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजवृन्द निषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सीम महिमा नित्य यौवना मदशालिनी। मदघूर्णित रक्ताक्षी मदपाटलगण्डभूः। चन्दनद्रवदिग्धाङ्गी चाम्पेय कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिधृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रुः शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी अमृतादिमहाशक्ति संवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया ध्वंसोज्ज्वलादिमालादिधरा रुधिरसंस्थिता कालरात्यादिशक्त्योघवृता स्निग्धौदनप्रिया महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रय संयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुढा न प्रीतमानसा समस्त भक्त सुखदा लाकिन्यम्बा स्वरूपिणी स्वादिष्टानाम्बुजगता चतुर्वक्त्र मनोहरा शूलाध्यायुध सम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठा मधुप्रीता बन्दिन्यादि समन्विता दध्यन्नासक्त हृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादि निषेविता मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्ति समन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी सहस्रदल पद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्ल संस्थिता सर्वतोमुखी सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुति स्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलाभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या वियदादि जगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायिनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासना लभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसा मत्ता मातृका वर्णरूपिणी महाकैलासनिलया मृणाल मृदुदोर्लता महनीया दया मूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्ष किङ्करी भूत कमला कोटिसेविता शिरस्थिता चन्द्रनिभा फालस्तेन्द्रधनुप्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलित दीर्घाक्षी धरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधि गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्त तिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालाप विनोदिनी सचामर रमावाणी सव्य दक्षिण सेविता आदिशक्ति रमेयात्मा परमा पावना कृतिः अनेक कोटि ब्रह्माण्ड जननी दिव्य विग्रह क्लीङ्कारी केवला गुह्या कैवल्य पददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्रयक्षरी दिव्य गन्धाढ्या सिन्धूर तिलकाञ्चिता उमा शैलेन्द्र तनया गौरी गन्धर्व सेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद ज्ञानदा ज्ञान विग्रह सर्ववेदान्त संवेद्या सत्यानन्द स्वरूपिणी लोपामुद्रार्चिता लीला क्लप्त ब्रह्माण्ड मण्डला अदृश्यादृश्य रहिता विज्ञात्री वेदवैदिका योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छा शक्ति ज्ञान शक्ति क्रिया शक्ति स्वरूपिणी। सर्वधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी। एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मैक्यैकस्वरूपिणी। बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्द बलिप्रिया। भाषारूपा बृहत्सेना भावा भावविवर्जिता। सुखाराध्या शुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजकृपा राजपीठ निवेशित निजाश्रिता। राज्यलक्ष्मी कोशनाथा चतुरंग बलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागर मेखला। दीक्षिता दैत्य शमनी सर्वलोकवशङ्करी। सर्वार्धदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधि विनिर्मुक्ता सदा शिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गुणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्र्या सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। सनकादि समाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्द कलिका प्रेमरूपा प्रियङ्करी। नाम पारायण प्रीता नन्दी विद्या नटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। दास्यप्रिया लयकरी लज्जारम्भादिवन्दिता। भवदा वसुधा वृष्टिः पापारण्यदवानला। दौर्भाग्यतूलवातूला जराध्वान्तर विप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घना घना। रोगपर्वतदम्भोळि मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महासना। अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गधात्री सुभगा त्रयम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुरादर्शा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दार कुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। श्री ललिता सहस्रनाम स्तोत्रम् ध्यानम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरामृतां मयूखैः अहमित्येव विभावये भवानी। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्य च कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदडिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्रलक्ष्मी परिवाह चलन्मीनाभलोचना। नवचम्पकपुष्पाभनासा दण्डविराजिता। ताराकान्तितिरस्कारि नासाभरणभासुरा। कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा। ताटङ्कयुगलीभूततपनोडुपमण्डला। पद्मरागशिलादर्श परिभाविकपोलभूः। नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा। शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला। कर्पूरवीटिकामोद समाकर्षद्दिगन्तरा। निजसल्लापमाधुर्य विनिर्भकृतकच्छपी। मन्दस्मितप्रभापूरमज्जत्कामे समानसा। अनाकलितसादृश्य चुबुकश्रीविराजिता। कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा। कनकाङ्गदकेयूर कमनीय भुजान्विता। रत्नग्रैवेय चिन्ताकलोलमुक्ता फलान्विता। कामेश्वर प्रेम रत्नमणिप्रतिपणस्तनी। नाभ्यालवाल रोमाणि लता फलकुचद्वयी। लक्ष्य रोमलता समुन्नेय मध्यमा। स्तनभारदळन्मध्य पट्टबन्धवलित्रया। अरुणारुण कौसुम्भ वस्त्र भास्वत्कटीतटी। रत्नकिङ्किणिकारम्य रसनादानुभूषिता। कामेश ज्ञात सौभाग्य मार्दवोरुदयान्विता। माणिक्य मकुटाकार जानुद्वय विराजिता। इन्द्रगोप परिक्षिप्त स्मरतूणाभजङ्घिका। गूढगुल्पा कूर्म पृष्ठ जयिष्णु प्रपदान्विता। नखदीधिति सञ्चन्न समज्जनतमो गुणा। पदद्वय प्रभाजाल पराकृत सरोरुहा। सिञ्जानमणि मञ्जीर मण्डित श्रीपदाम्बुजा। मराळी मन्दगमना महालावण्य सेवधिः। सर्वारुणा नवद्याङ्गी सर्वाभरणभूषिता। शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा। सुमेरु मध्य शृङ्गस्था श्रीमन्नगरनायिका। चिन्तामणि गृहान्तस्था पञ्चब्रह्मासनस्थिता। महापद्माटवी संस्था कदम्बवनवासिनी। सुधासागर मध्यस्था कामाक्षी कामदायिनी। देवर्षिगण सङ्घात स्तूयमानात्मवैभव। भण्डासुरवधोद्युक्त शक्तिसेना समन्विता। सम्पत्करी समारूढ सिन्धुरव्रज सेविता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। चक्रराजरथारूढ सर्वायुध परिष्कृता। गेयचक्ररथारूढ मन्त्रिणी परिसेविता। किरिचक्ररथारूढ दण्डनाथ पुरस्कृता। ज्वालामालिनिका क्षिप्त वह्नि प्राकार मध्यगा। भण्डसैन्यवधोद्युक्त शक्ति विक्रमहर्षिता। नित्या पराक्रमाटोपनिरीक्षण समुत्सुका। भण्डपुत्रवधोद्युक्त बाला विक्रमनन्दिता। मन्त्रिण्यम्बा विरचित विषङ्गवधतोषिता। विशुक्र प्राणहरण वाराही वीर्यनन्दिता। कामेश्वर मुखालोक कल्पित श्रीगणेश्वर। महागणेश निर्विन्न विघ्न यन्त्र प्रहर्षिता। भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्रवर्षिणी। कराङ्गुलिनखोत्पन्न नारायण दशाकृतिः। महापाशुपतास्त्राग्नि निर्दग्धासुरसैनिका। कामेश्वरास्त्र निर्दग्ध सभण्डासुरशून्यका। ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभव। हरनेत्राग्नि सन्दग्ध काम सञ्जीवनौषधिः। श्रीमद्वाग्भवकूटैक स्वरूप मुख पङ्कजा। कण्ठाधक्कटि पर्यन्त मध्यकूटस्वरूपिणि। शक्तिकूटैकतापण्य कट्यधो भागधारिणि। मूलमन्त्रात्मिका मूलकूटत्रय कळेबरा। कुलामृतैकरसिका कुलसङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचार तत्परा। मूलाधारैकनिलया ब्रह्मग्रन्थि विभेदिनी। मणिपूरान्तरुदिता विष्णुग्रन्थि विभेदिनी। आज्ञाचक्रान्तराळस्था रुद्रग्रन्थि विभेदिनी। सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी। तटिलता समरुचि षट्चक्रोपरि संस्थिता। महाशक्तिः कुण्डलिनी विसतन्तुतनीयसी। भवानी भावनागम्या भवारण्यकुठारिका। भद्रप्रिया भद्रमूर्तिर्भक्त सौभाग्यदायिनी। भक्तप्रिया भक्तिगम्या भक्तिवस्या भयापहा। शाम्भवी शारदाराध्या सर्वाणि सर्मदायिनी। शाङ्करी श्रीकरी साध्वी शरश्चन्द्रनिभानना। शातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमधनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निःसंशया संशयज्ञी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्न्यासा मृत्युमधनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टदूरा दुराचार शमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणि महेश्वरी महादेवी महालक्ष्मी मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डल मध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मराग समप्रभा पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्दा विज्ञानघनरूपिणी ध्यान ध्यातृध्येय रूपा धर्मा धर्म विवर्जिता विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदा शिवानुग्रहदा पञ्चकृत्य परायणा भानुमण्डल मध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावलिः सहस्रशीर्ष वदना सहस्राक्षी सहस्रपात् आब्रह्मकीट जननी वर्णाश्रम विधायिनी निजज्ञारूप निगमा पुण्या पुण्यफलप्रदा श्रुति सीमन्त सिन्दूरी कृत पादाब्जधूलिका सकलागम सन्दोह सुक्ति सम्पुट मौक्तिका पुरुषार्थ प्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिका नादि निधना हरिब्रह्मेन्द्र सेविता नारायणी नादरूपा नाम रूप विवर्जिता ह्रीङ्कारी ह्रीमती ह्रीज्या हेयोपादेय वर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणी रस्या रणत्किङ्किणि मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया राशाकरी राक्षसघ्नी रामा रमणलम्पटा काम्या कामकलारूपा कदम्ब कुसुमप्रिया कल्याणी जगती कन्दा करुणारससागरा कलावती कलालासा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचल निवासिनी विधात्री वेद जननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रसि क्षेत्र क्षेत्रज्ञपालिनी क्षयवृद्धि विनुर्मुक्ता क्षेत्रपाल समर्चिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाश विमोचिनी संहृता शेषपाषाण्डा सदाचार प्रवर्तिका तापत्रयाग्निसन्तप्त समाह्लादवचन्द्रिका तरुणी तापसाराढ्या तनुमध्या तमोपहा चितिस्तत्पदलक्षार्था चिदेकरसरूपिणी स्वात्मानन्दल विभूत ब्रह्माद्यानन्द सन्ततिः परा प्रत्यच्यति रूपा पश्यन्ति परदेवता। मध्यमा वैखरी रूपा भक्तमानसहंसिका। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता। शृङ्गाररस सम्पूर्णा जया जालन्धरस्थिता। ओढ्यानपीठनिलया बिन्दुमण्डलवासिनी। रहो यागक्रमाराध्या रहस्तर्पणतर्पिता। सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता। षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी। नित्या षोडशिकारूपा श्रीकण्ठार्थशरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। महाकामेश नयन कुमुदाह्लाद कौमुदी। भक्तहार्दतमोभेद भानुमध्वानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा। चिच्चक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सीम महिमा नित्य यौवना मदशालिनी। मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः। चन्दनद्रोदिग्धाङ्गी चाम्पेय कुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी। कुलकुण्डालया कौलमार्गतत्परसेविता। कुमारगणनाधाम्बा तुष्टिः पुष्टिर्मतिधृतिः। शान्तिः स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी शुभ्रु शोभना सुरनायिका। कालकण्ठी कान्तिमती क्षोभिनी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना। खट्वाङ्गादिप्रहरणा वदनैकसमन्विता। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी। अमृतादिमहाशक्ति संवृता डाकिनीश्वरी। अनाहताब्जनिलया श्यामा भावदनद्वया। ध्वंसोज्ज्वलादिमालादिधरा रुधिरसंस्थिता। कालरात्यादिशक्त्योघवृता स्निग्धौदनप्रिया। महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदनत्रय संयुता। वज्रादिकायुधोपेता डामर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गुढा न प्रीतमानसा। समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। स्वादिष्टानाम्बुजगता चतुर्वक्त्रमनोहरा। शूलाध्यायुध सम्पन्ना पीतवर्णातिगर्विता। मेधोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता। दद्यन्नासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता। अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता। हरिद्रान्नैकरसिका हाकिनी रूपधारिणी। सहस्रदल पद्मस्था सर्ववर्णोपशोभिता। सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधा मतिर्मेधा श्रुति स्मृतिरनुत्तमा। पुण्यकीर्तिः पुण्यलाभ्या पुण्यश्रवणकीर्तना। पुलोमजार्चिता बन्धमोचनी बन्धुरालका। विमर्शरूपिणी विद्या वियदादि जगत्प्रसूः। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। कात्यायिनी कालहन्त्री कमलाक्षनिषेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी। मैत्र्यादिवासना लभ्या महाप्रणयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी। माध्वीपानालसा मत्ता मातृका वर्णरूपिणी। महाकैलासनिलया मृणाल मृदुदोर्लता। महनीया दया मूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्ष किङ्करी भूत कमला कोटिसेविता। स्थिरस्थिता चन्द्रनिभा फालस्तेन्द्रधनुप्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी धरान्दोलित दीर्घाक्षी धरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधि गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्त तिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालाप विनोदिनी सचामर रमावाणी सव्य दक्षिण सेविता आदिशक्ति रमेयात्मा परमा पावना कृतिः अनेक कोटि ब्रह्माण्ड जननी दिव्य विग्रह क्लीङ्कारी केवला गुह्या कैवल्य पददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्रयक्षरी दिव्य गन्धाढ्या सिन्धूर तिलकाञ्चिता उमा शैलेन्द्र तनया गौरी गन्धर्व सेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद ज्ञानदा ज्ञान विग्रह सर्ववेदान्त संवेद्या सत्यानन्द स्वरूपिणी लोपामुद्रार्चिता लीला क्लप्त ब्रह्माण्ड मण्डला अदृश्यादृश्य रहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छा शक्ति ज्ञान शक्ति क्रिया शक्ति स्वरूपिणी सर्वधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मैक्यैकस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्द बलिप्रिया भाषारूपा बृहस्सेना भावा भाव विवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राजदायिनी राज्यवल्लभा राजकृपा राजपीठ निवेशित निजाश्रिता राज्यलक्ष्मी कोशनाथा चतुरङ्ग बलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागर मेखला दीक्षिता दैत्य शमनी सर्वलोकवशङ्करी सर्वार्धदात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधि विनिर्मुक्ता सदा शिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गुणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्र्या सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादि समाराध्या शिवज्ञानप्रदायिनी चित्कलानन्द कलिका प्रेम रूपा प्रियङ्करी नाम पारायण प्रीता नन्दी विद्यानटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी दास्य प्रिया लयकरी लज्जा रम्भादिवन्दिता भवदा वसुधा वृष्टि पापारण्य दवानला दौर्भाग्यतूलवातूला जराध्वान्तर विप्रभा भाग्याब्धि चन्द्रिका भक्त चित्त केकि घना घना रोगपर्वत दम्भोळि मृत्युदारु कुठारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गधात्री सुभगा त्रयम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुरादर्शा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी।